श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 53 सर्गः। धूम्राक्षं निहतं श्रुत्वा रावणो राक्षसेश्वरः क्रोधेन महताविष्टः निःश्वसन्नुरगो यथा। दीर्घमुष्णं विनिश्वस्य क्रोधेन कलुषीकृतः अब्रवीद्राक्षसं शूरं वज्रदंष्ट्रं महाबलम्। गच्छत्वं वीरनिर्याहि राक्षसैः परिवारितः जहि दाशरथिं रामं सुग्रीवं वानरैः सह। तथेत्युक्त्वा द्रुततरं मायावी राक्षसेश्वरः निर्जगामबलैः सार्धं बहुभिः परिवारितः। नागैरश्वैः खरैरुष्ट्रैः संयुक्तः सुसमाहितः पताकाध्वजचित्रैश्च रथैश्च समलङ्कृतः। ततो विचित्रकेयूरमकुटैश्च विभूषितः तनुत्राणि च संरुध्य स धनुर्निर्ययौ द्रुतम्। पताकालङ्कृतं दीप्तं तप्तकाञ्चनभूषणं रथं प्रदक्षिणं कृत्वा समारोहच्चमूपतिः। यष्टिभिस्तोमरैश्चित्रैः शूलैश्च मुसलैरपि भिण्डिवालैश्च पाशैश्च शक्तिभिः पट्टिसैरपि खड्गैश्चक्रैर्गदाभिश्च निशितैश्च परश्वथैः पदातयश्च निर्यान्ति विविधाः शस्त्रपाणयः। विचित्रवाससः सर्वे दीप्ता राक्षसपुङ्गवाः गजामदोत्कटाः शूराः चलन्त इव पर्वताः। ते युद्धकुशलैरूढाः तोमराङ्कुशपाणिभिः अन्ये लक्षणसंयुक्ताः शूरारूढा महाबलाः। तद्राक्षसबलं घोरं विप्रस्थितमशोभत प्रावृट्काले यथा मेघाः नर्दमानाः सविद्युतः। निःसृता दक्षिणद्वारात् अंगदो यत्र यूथपः तेषां निष्क्रममाणानाम् अशुभं समजायत। आकाशाद्विघनात् तीव्राः उल्काश्चाभ्यपतंस्तदा वमन्त्यः पावकज्वालाः शिवा घोरं ववासिरे। व्याहरन्ति मृगा घोराः रक्षसां निधनं तदा समापतन्तो योधास्तु प्रास्खलन् भयमोहिताः। ये तान् औत्पातिकान् दृष्ट्वा वज्रदंष्ट्रो महाबलः धैर्यम् आलम्ब्य तेजस्वी निर्जगामरणोत्सुकः। तांस्तु निष्क्रमतो दृष्ट्वा वानराजितकासिनः प्रणेदुः सुमहानादान्
पूरयंश्च दिशो दश। ततः प्रवृत्तं तुमुलं हरीणां राक्षसैः सह घोराणां भीमरूपाणाम् अन्योन्यवधकाङ्क्षिणाम्। निष्पतन्तो महोत्साहाः भिन्नदेहशिरोधराः रुधिरोक्षितसर्वाङ्गाः न्यपतन् जगतीतले। केचिदन्योन्यमासाद्य शूराः परिघपाणयः चिक्षिपुर्विविधं शस्त्रं समरेष्वनिवर्तिनः। द्रुमाणाञ्च शिलानाञ्च शस्त्राणाञ्चापि निस्वनः श्रूयते सुमहांस्तत्र घोरो हृदयभेदनः। रथनेमिस्वनस्तत्र धनुषश्चापि निस्वनः शङ्खभेरीमृदङ्गानां बभूव तुमुलस्वनः। केचिदस्त्राणि संसृज्य बाहुयुद्धम् अकुर्वता तलैश्च चरणैश्चापि मुष्टिभिश्च द्रुमैरपि जानुभिश्च हताः केचित् भिन्नदेहाश्च राक्षसाः। शिलाभिश्चूर्णिताः केचित् वानरैर्युद्धदुर्मदैः वज्रदंष्ट्रो भृशं बाणैः रणे वित्रासयन् हरीन्। चचारलोकसंहारे पाशहस्त इवान्तकः बलवन्तोऽस्त्रविदुषः नानाप्रहरणारणे जघ्नुर्वानरसैन्यानि राक्षसाः क्रोधमूर्च्छिताः। निघ्नतो राक्षसान् दृष्ट्वा सर्वान् वालिसुतो रणे क्रोधेन द्विगुणाविष्टः संवर्तकैवानलः। तान् राक्षसगणान् सर्वान् वृक्षमुद्यम्य वीर्यवान् अङ्गदः क्रोधतां राक्षः सिंहः क्षुद्रमृगानिव चकारकदनं घोरं शक्रतुल्यपराक्रमः। अङ्गदाभिहतास्तत्र राक्षसा भीमविक्रमाः विभिन्नशिरसः पेतुः विकृता इव पादपाः। रथैरश्वैर्ध्वजैश्चित्रैः शरीरैर्हरिरक्षसां रुधिरेण च सञ्छन्ना भूमिः भयकरी तदा। हारकेयूरवस्त्रैश्च शस्त्रैश्च समलङ्कृता भूमिर्भाति रणे तत्र शारदीव यथा निशा। अङ्गदस्य च वेगेन तद्राक्षसबलं महत् प्राकम्पत तदा तत्र पवनेनाम्बुदो यथा। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 53 सर्गः।